पञ्चपञ्चाशः सर्गः। एष ते नृगशापस्य विस्तरोभिहितो मया यद्यस्ति श्रवणे श्रद्धा शृणुष्वेहापरां कथाम्। एवमुक्तस्तु रामेण सौमित्रिपुनरब्रवीत् तृप्तिराश्चर्यभूतानां कथानां नास्ति मे नृप। लक्ष्मणेनैव मुक्तस्तु राम इक्ष्वाकुनन्दनः कथां परमधर्मिष्ठां व्याहर्तुमुपचक्रमे। आसीद् राजा निमिर्णाम इक्ष्वाकूणा महात्मनां पुत्रो द्वादशमो वीर्ये धर्मे च परिनिष्ठितः। स राजा वीर्यसम्पन्नः पुरं देवपुरोपमं निवेशयामास सत्त निवेशयामास तदा अभ्याशे गौतमस्य तु। पुरस्य सुकृतं नाम वैजयन्तमिति श्रुतं निवेशं यत्र राजर्षेर्निमिश्चक्रे महायशाः। तस्य बुद्धे समुत्पन्ना निवेश्य सुमहापुरं यजेयं दीर्घसत्रेण पितुप्रह्लादयन्मनः। ततः पितरमामन्त्र्य इक्ष्वाकुं हे मनोसुतं वसिष्ठं वरयामास पूर्वं ब्रह्मर्षिसत्तमम्। अनन्तरं स राजर्षेर्निमेरिक्ष्वाकुनन्दनः अत्रिमङ्गिरसं चैव भृगुं चैव तपोनिधिम्। तमोवाच वसिष्ठस्तु निमिं राजर्षिसत्तमं वृतोऽहं पूर्वमिन्द्रेण अन्तरं प्रतिपालय। अनन्तरं महाविप्रो गौतमप्रत्यपूरयत् वसिष्ठोऽपि मातेजा इन्द्रयज्ञमथाकरोत्। निमेस्तु राजा विप्रांस्तान् समानीय नराधिपः अयजद्धिमवत्पार्श्वे स्वपुरस्य समीपतः। पञ्चवर्षसहस्राणि राजा दीक्षामथाकरोत्। इन्द्रयज्ञावसाने तु वसिष्ठो भगवान् ऋषिः सकाशमागतो राज्ञो हौत्रं कर्तुमनिन्दितः। तदन्तरमथापश्यत् गौतमेनाभिपूरितम् कोपेन महताविष्टो वसिष्ठो ब्रह्मणः सुतः। स राज्ञो दर्शनाकाङ्क्षे मुहूर्तं समुपाविशत् तस्मिन्नह नीराजर्षेर्निद्रयापहृतो भृशं। ततो मन्योर्वसिष्ठस्य प्रादुरासीन्महात्मनः अदर्शनेन राजर्षेर्व्याहर्तुमुपचक्रमे। यस्मात्त्वमन्यं मृतवान् मामवज्ञाय पार्थिव चेतनेन विना भूतो देहस्ते पार्थिवैष्यति। ततः प्रबुद्धो राजा तु श्रुत्वा शापमुदाहृतं ब्रह्मयोनिमथोवाच स राजा क्रोधमूर्च्छितः। अजानथ शयानस्य क्रोधेन कलुषीकृतः।
उक्तवान् मम शापाग्निं यमदण्डमिवापरम् तस्मात् तवापि ब्रह्मर्षे चेतनेन विनाकृतः तेहस्स सुचेरप्रख्यो भविष्यति न संशयः इति रोषवशादुभौ तदानीम् अन्योन्यं शपितो नृपद्विजेन्द्रौ सहसैव बभूवतुर्विदेहौ तत्तुल्याधिगतप्रभाभवन्तौ इत्यार्षे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये उत्तरकाण्डे पञ्चपञ्चाशः सर्गः।